ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तदेकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासाश्रयविधिप्रकरणे भवामः। अस्य प्रकरणस्य दशमः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे अस्माभिः सम्प्रसारणस्य इति सम्प्रसारणस्य दीर्घविधायकं सूत्रं पठितम्। उदाहरणं साधितं कौमुदगन्धीपुत्रः। तत्र कौमुदगन्ध्यापुत्रः इत्यत्र पुत्रे शब्दे परे कौमुदगन्ध्या इत्यत्र यकारस्य ई सम्प्रसारणं शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यनेन सूत्रेण कृतम्। अतः इकारः ह्रस्वः लब्धः, तस्य ह्रस्वस्य इकारस्य दीर्घः ईकारः अत्र विहितः सम्प्रसारणस्य इत्यनेन सूत्रेण। एवमेव तत्र कौमुदगन्धीपतिः पतिशब्दे परतः अपि अस्माभिः उदाहरणान्तरं दृष्टं साधितं। पुनश्च व्यवस्थितविभाषया ह्रस्वः न भवति, नाम इको ह्रस्वो म्योगालवस्य इत्यनेन सूत्रेण अत्र ह्रस्वो न भवति, सा व्यवस्थितविभाषा इति कृत्वा। ततश्च तत्र परमकारीषगन्धीपुत्रः इत्यत्र परमकारीषगन्ध्या इति शब्दस्य ष्यङन्तत्वाभावात् कारीषगन्धी इत्यस्य एव ष्यङन्तत्वात् तत्र शङः सम्प्रसारणम् इत्यनेन शङः सम्प्रसारणम् इत्यादिसूत्रेण परमकारीषगन्ध्या इत्यत्र सम्प्रसारणस्य अप्राप्तौ। तत्र प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम् इत्यस्याः परिभाषायाः तत्र प्रतिषेधपरिभाषा पठिता स्त्रीप्रत्यये चानुपसर्जनेन इति। तया च परिभाषया तत्र परमकारीषगन्धीपुत्रः परमकारीषगन्ध्या इति शब्दात् परतः पुत्पुत्रे शब्दे परे अपि तत्र ष्यङन्तरहितस्यापि तत्र सम्प्रसारणं विहितं। यतः ष्यङन्तत्वं तु तत्र कारीषगन्ध्या इत्यस्य एव आसीत्, परन्तु परमकारीषगन्ध्या इत्यस्यापि तत्र सम्प्रसारणद्वारा तत्र परमकारीषगन्धीपुत्रः इति प्रयोगः साधितः। ततः च परं तत्र प्रत्युदाहरणविचारः नाम तत्र अनुपसर्जने इति पदकृत्यत्वम् अस्माभिः पठितं। नाम अनुपसर्जने इति किमर्थं पठितं सूत्रे इति चेत् उपसर्जने त्यदादिनियमप्रवृत्तिः यथा स्यात्, त्यदादिनियमप्रवृत्त्या सम्प्रसारणं च यथा न स्यात्, तदर्थम् अस्माभिः तत्र उपसर्जने इति पदचारितार्थ्यम् अथवा उपसर्जन इति नाम तत्र परिभाषायाम् उपसर्जने इति पदस्य तत्र प्रयोजनम् अतिकारीषगन्ध्यपुत्रः इत्यत्र सम्प्रसारणं न स्यात् इति एतद्रूपं प्रयोजनं तत्र दृष्टम्। एतावान् विषयः अस्माभिः गतपाठे पठितः। तदद्य प्रकरणस्यास्य 11 पाठः भवत्यारब्धः। तत्र अग्रिमं सूत्रम् अस्माभिः पठ्यते। अग्रिमं हि सूत्रं भवति एवं बन्धुनि बहुव्रीहौ इति। बन्धुनि बहुव्रीहौ इति एतत् सूत्रम् अपि सम्प्रसारणविधायकं सूत्रम् एव वर्तते, परन्तु शङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यत्र यानि निमित्तानि आसन्, निमित्तद्वयमेव आसीत्, नाम पुत्रशब्दे परतः अपि च
पतिशब्दे परतः अधुना शब्दः परिवर्तितः वर्तते। अतः किञ्च अन्यदपि निमित्तं बहुव्रीहौ इदं कार्यम् अग्रे उच्यमानं वर्तते। अस्तु, पदपरिचयं कुर्मः। बन्धुनि इति सप्तमी विभक्तेः एकवचनम् अस्ति। बहुव्रीहौ इति तु इत्यपि सप्तमी विभक्तेः एकवचने एव अस्ति। बन्धुनि इति एषा निमित्तसप्तमी भवति। बहुव्रीहौ इति तु निमित्तसप्तमी न भवति, विषयसप्तमी भवतु। श्यङः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यस्मात् सूत्रात् श्यङः सम्प्रसारणम् इति लभ्यते अनुवृत्त्या। ततः सूत्रार्थः अस्ति अस्माभिः द्रष्टव्यः, परन्तु ततः पूर्वं व्याख्यात्रा कश्चन विशेषः उच्यते वा इति पश्यामः। नैव, न उच्यते। साक्षात् उदाहरणचर्चा क्रियते। अतः मूले सूत्रार्थः उक्तः वा एवं मूले सूत्रार्थः उक्तः। पश्यामः किमुक्तं। बन्धुशब्दे उत्तरपदे श्यङः सम्प्रसारणं स्यात् बहुव्रीहौ, एवं किल। बन्धुशब्दे उत्तरपदे उत्तरतः यदा बन्धुशब्दः भवति, पूर्वं तु पतिशब्दः अपि च पुत्रशब्दः अथवा पतिशब्दः परतः अस्ति, तदा इदं सम्प्रसारणं भवति स्म इत्यर्थः। परन्तु इदानीं तु अत्र बन्धुशब्दः परतः यदि, तर्हि सम्प्रसारणं भविष्यति। किञ्च तत्र बहुव्रीहिसमासः अपेक्षितः। बहुव्रीहिसमासस्थः एव बन्धुशब्दः परतः वर्तते यदि, तर्हि ततः पूर्वं यत् श्यङन्तं वर्तते तस्य श्यङन्तस्य सम्प्रसारणं भवति बहुव्रीहौ इत्यर्थः। किं कथयति व्याख्याता? कारीषगन्धी बन्धुरिति इति। तर्हि कारीषगन्ध्या एतावत्पर्यन्तं तु रूपसिद्धिः या अस्ति तां रूपसिद्धिं वयं जानीमः। तत्र पुनः वक्तव्यमिति नास्ति प्रायः, यतः अस्माभिः पूर्वं द्वित्रेषु उदाहरणेषु कारीषगन्ध्या एतावत्पर्यन्तम् अस्माभिः पठितं। तत्र कथयति, किं कथयति अग्रे। अत्र पत्युत्तर व्याख्यातारं पश्यन्तु। अत्र पत्युत्तरपदत्वाभावात् तत्पुरुषत्वाभावाच्च पूर्वेण न प्राप्तिः इति। पत्युत्तरपदत्वाभावादेव कुतः? पुत्र इत्यपि वक्तव्यं। पुत्रपत्युत्तरपदत्वाभावात् इति वक्तव्यं, यतः पूर्वसूत्रेण केवले पतिशब्दे परतः एव सम्प्रसारणं क्रियते इति अस्ति वा? नास्ति खलु। पुत्रशब्दे परतः अपि सम्प्रसारणं क्रियते किल। अतः व्याख्यात्रा एवं वक्तव्यम्। अत्र पुत्रपत्युत्तरपदत्वाभावात् तत्पुरुषत्वाभावाच्च, तत्पुरुषः नास्ति तत्र, तत्पुरुषोऽपि अपेक्षितः, पूर्वेण न प्राप्तिः, नाम प्राक्तनं यत् सूत्रं भवति तेन अत्र प्राप्तिः न जायते इति। एवं तर्हि कारीषगन्ध्या बन्धुः यस्य अथवा अस्य इति सः कारीषगन्धिबन्धुः इति अत्र नाम एतद् बहुव्रीहिसमासस्थं लौकिकं विग्रहं वयं कृतवन्तः। अलौकिकः विग्रहः कथं? कारीषगन्ध्या सु बन्धुसु। अनेकमन्यपदार्थे इत्यनेन समासः प्रातिपदिकसंज्ञा सुब्लुक्। कारीषगन्ध्या बन्धु इत्यवस्थायां बन्धुशब्दः परतः वर्तते इति कृत्वा
कारीषगन्ध्या इत्यत्र यः वर्तते य इति वर्णः स च नाम कारीषगन्ध्यादि ष्यङन्तः अस्ति एव। कथमस्ति तदस्माभिः पूर्वं पठितमेव। अणियोरनार्षयोर्गुरुपोत्तमयोः ष्यङ्गोत्रे इत्यादिभिः तत्र ष्यङ् विधीयते इति अस्माभिः पठितमेव। अतः अत्र कारीषगन्ध्या इत्यत्र विद्यमानः यः य वर्णः तस्य सम्प्रसारणं बन्धुनि बहुव्रीहौ इत्यनेन। इज्ञणः सम्प्रसारणमिति परिभाषया य स्थाने इ इति सम्प्रसारणं यथा प्राक्तनप्रयोगेषु तद्वदेव। इ कारीषगन्ध् इ आ बन्धु सम्प्रसारणाच्च इकारस्य आकारस्य च पूर्वरूपम् इ इत्येव रूपं भवति। कारीषगन्धि बन्धु इत्यवस्थायां ततः सम्प्रसारणस्य इति यत् पठितम् अस्माभिः तेन सम्प्रसारणवर्णस्य अस्य दीर्घो भवति। एवं किल कारीषगन्धि बन्धुः इति शब्दः सिद्धः भवति इति। अग्रे किं कथयति? व्याख्याता तु वार्तिकं प्रविशन् अस्ति। मूले किमपि उक्तं वा? उदाहरणानन्तरं प्रत्युदाहरणमेकं चर्चितं। किमुक्तं? बहुव्रीहौ इति किम् इत्युक्तं। नाम बहुव्रीहौ एव बन्धुशब्दे परतः सम्प्रसारणं। यदि बहुव्रीहिः नास्ति तर्हि बन्धुशब्दे परतः सम्प्रसारणं न भवति। अतः कथयति, मूले पश्यन्तु। कारीषगन्ध्यायाः बन्धुः कारीषगन्ध्या बन्धुः इत्येव तत्र सम्प्रसारणमपि नास्ति, सम्प्रसारणं नास्ति यदि पूर्वरूपमपि नास्ति, पूर्वरूपं यदि नास्ति तर्हि दीर्घोऽपि तत्र नास्ति सम्प्रसारणस्य। अतः तत्र कारीषगन्ध्या एवमेव तिष्ठति। एवं किल? अतः कारीषगन्ध्यायाः बन्धुः कारीषगन्ध्या बन्धुः इति सिद्धम्। अग्रे पुनः मूले एव अस्माभिः अग्रिमं वाक्यं चिन्तनीयं वर्तते। ततः परं वार्तिकं प्रवेक्ष्यामः। किं कथयति? क्लीबनिर्देशस्तु शब्दस्वरूपापेक्षया इति। अत्र मम पुस्तके शब्दस्वरूपापेक्षया एतदनन्तरं पूर्णविरामः नास्ति। यदि भवतां पुस्तके अपि तथा अस्ति तर्हि तत्र पूर्णविरामं स्थापयन्तु। तत्र पूर्णविरामस्य अस्ति अपेक्षा। यतः आर्तिकेन सम्बन्धः नास्ति। अत्र एतावत्पर्यन्तमेव वाक्यपरिसमाप्तिः भवतु। किमुच्यते? क्लीबनिर्देशस्तु शब्दस्वरूपापेक्षया। नाम क्लीबनिर्देशः कृतः क्व? सूत्रे बन्धुनि इति उक्तं। बन्धौ इति अपि खलु वक्तुं शक्यते स्म। किमर्थं तत्र बन्धुनि इति उच्यते चेत् तत्र बन्धु इत्यस्य तत्र शब्दस्वरूपं कीदृशं शब्दस्वरूपं? बन्धु एतादृशं शब्दस्वरूपं तत्र शब्दस्वरूपम् अत्र विशेष्यत्वेन स्वीक्रियते। अतः तस्य विशेषणत्वेन बन्धुनि इति नपुंसकलिङ्गे प्रयुज्यते इत्यर्थः। नाम शब्दस्वरूपं कीदृशं शब्दस्वरूपं? बन्धु इत्याख्यं शब्दस्वरूपम्। अतः सामान्यतया नपुंसकलिङ्गे एतस्य व्यवहारः कृतः। अत्र बहुविशेषः नास्ति। किमपि नपुंसकलिङ्गं प्रयुज्य सूत्रकारेण तत्र कश्चन विशिष्टः सिद्धान्तः अत्र कथनीयः अस्ति इति नास्ति। एवं किल? अतः अत्र तन्नाम शब्दस्वरूपम् इति अध्याहृत्य अस्य नाम शब्दस्वरूपम् इति अध्याहृत्य तेन सह विशेषणभावम् उत्पाद्य अत्र नपुंसकलिङ्गस्य सङ्गतिर्बोध्या इति अभिप्रायः। नाम क्लीबनिर्देशस्तु शब्दस्वरूपापेक्षया। नाम शब्दस्वरूपं नपुंसकलिङ्गे भवति। अतः तस्य अपेक्षाद्वारा अत्र नपुंसकलिङ्गं कृतं वर्तते सूत्रकारेण। तथा विशेषः अत्र नपुंसकलिङ्गग्रहणे नास्ति। अस्तु। पुल्लिङ्गे अपि सः प्रयोक्तुं शक्नोति स्म। बन्धौ नाम बन्धुशब्दे परतः इति। परन्तु अत्र मुनिः स्वतन्त्रः, ऋषिः स्वतन्त्रः अत्र। अस्तु।
अग्रे किं कथयति चेत् तत् पश्यामः। वार्तिकम् अस्ति। व्याख्याता कथयति मातै मातृकमातृषु वेति, अर्थात् मूले वार्तिकं पठनीयं। वार्तिकं वर्तते एवं मातै मातृकमातृषु वा, तत्र मातच् च मातृक च मातृच, मा तत्र मातै मातृमातरः तासु, मातै मातृकमातृषु, एवं किल इति। अथवा मातरः इति स्त्रीत्वेन यदि अस्य विग्रहः प्रदर्शनीयः तर्हि तु मातै मातृका मातच्च मातृका च माता च, एवं विग्रहः दर्शनीयः स्यात् इतरेतरयोगद्वन्द्वे। ततः एव तत्र बहुवचने मातै, तत्र मातै मातच् मातृक् इत्यत्र चकारस्य सन्धिवशात् ञ, सन्धिकार्यवशात् ञ इति आगतः। वस्तुतः चकारान्तता तस्य। अतः मातै मातृकमातरः तासु, मातै मातृकमातृषु इति निमित्तसप्तमी वर्तते। अर्थात् तस्मिन्निति निर्दिष्टे पूर्वस्य इति उपतिष्ठते इत्यर्थः। ततः कथयति वा, वा इति विभाषार्थे उपयुज्यते इति वयं जानीमः। अस्तु, अग्रे कथयति क्रमशः उदाहरणानि द्रष्टव्यानि सन्ति। वार्तिकस्य अर्थः कः? अर्थः आदौ द्रष्टव्यः। तत्र व्याख्यातारं पश्यन्तु। वार्तिकमिदम् अग्रे कथयति मातच् मातृका मातृ, येषु परेषु, नाम एते क्रमशः यदा परतः भवन्ति तदा श्यङः सम्प्रसारणं वा वक्तव्यम् इत्यर्थः। तर्हि श्यङन्तस्य विकल्पेन सम्प्रसारणं वक्तव्यम् इति अस्य वार्तिकस्य अर्थः। अस्तु, एकमेकम् उदाहरणं पश्यामः। कथयति मातचि उदाहरति कारीषगन्धी मातः, कारीषगन्ध्या मातः, सत्यं विकल्पेन खलु सम्प्रसारणम्। अथ मातच् इति शब्दे परतः मातचि परतः रूपद्वयं लभ्यते। कारीषगन्धी मातः इति सम्प्रसारणयुक्तं रूपं, कारीषगन्ध्या मातः इति द्वितीयं तत्र सम्प्रसारण रहितं रूपं। बहुव्रीहौ एव इदम् अग्रे वक्ष्यति। नाम एतत् सूत्रे इदं वार्तिकं पठितम् इति कृत्वा इदञ्च सूत्रं बहुव्रीहि विषयं भवति इति कृत्वा अत्र इमानि अस्य वार्तिकस्य उदाहरणानि अपि बहुव्रीहि समासस्थानि एव अस्माभिः ज्ञातव्यानि इत्यर्थः। अस्तु, तर्हि कथं विग्रहः कर्तव्यः? कारीषगन्ध्या माता यस्याः, अथवा यस्य, पुल्लिङ्गे कारीषगन्ध्या माता यस्य इति। तत्र कारीषगन्ध्यासु मातृसु अनेकमन्यपदार्थे इत्यनेन तत्र बहुव्रीहि समासः प्रातिपदिकसंज्ञा सुलुकु। कारीषगन्ध्या मातृ इति लभ्यते। अत्र कारीषगन्ध्या श्यङन्तम् अस्ति, यथा पूर्वमुक्तं तद्वत्। अतः यवर्णस्य स्थाने सम्प्रसारणं विकल्पेन, सम्प्रसारणाच्च पूर्वरूपं दीर्घादिकं सर्वं भवति सम्प्रसारणपक्षे। अतः कारीषगन्धी मातृ इति लभ्यते। समीचीनं। तत्र अग्रे कथयिष्यति ग्रन्थकारः स्वयमेव। नाम मातृशब्दस्य मातच् इति आदेशः भवति। वार्तिके मातच् इति पठितः खलु। अतः
तत्र निपातनवशादेव मातृशब्दस्य मातच् इति आदेशः भवति, तस्य च चकारः इति संज्ञकः भवति, माता इति अकारान्तता लभ्यते। अतः मातृशब्दस्य मात इति आदेशे सति कारीषगन्धी माता इति लभ्यते बहुव्रीहौ। अतः कारीषगन्धी मात इत्यत्र सुप्रत्ययः सस्यरूपे विसर्गे सति कारीषगन्धी मातः इति प्रथमाविभक्तेः एकवचने सिद्ध्यति इति। यत्र तु पक्षे यत्र सम्प्रसारणं न भवति तत्र कारीषगन्ध्या एवमेव तिष्ठति, अतः कारीषगन्ध्या मातः इत्यपि प्रयोगः सिद्ध्यति इत्यर्थः। एवं किल। अग्रे कारीषगन्धी मातृकः व्याख्याता किं कथयति? मातृके उदाहरति, नाम इदानीं मातृक इति शब्दे परतः उदाहरति इति। तत्र किम् उदाहरणं? कारीषगन्धी मातृकः, कारीषगन्ध्या मातृकः इति। अत्रापि विग्रहः तद्वदेव समानः। कारीषगन्ध्या माता यस्य, पूर्ववत् समासः प्रातिपदिकसंज्ञा सुब्लुक् विग्रहादिकं सर्वं विधाय ततः परं समासादिकं कृत्वा इत्यर्थः। किं लभ्यते? कारीषगन्ध्या मातृ। समीचीनं। तर्हि कारीषगन्ध्या इत्यत्र विकल्पेन सम्प्रसारणपक्षे कारीषगन्धी मातृ तद् पूर्वरूपं सम्प्रसारणस्य इत्यनेन दीर्घादिकं कृत्वा कारीषगन्धी मातृ। कारीषगन्धी मातृ इत्यवस्थायां व्याख्यातारं पश्यन्तु। नद्युरुतश्च इति कप्, नद्युरुतश्च इत्यनेन सूत्रेण कप् प्रत्ययः क्रियते। नद्युरुतश्च इति सूत्रम् अस्माभिः पठितं वर्तते, तत्पुरुषे पठितं वर्तते। यद्यपि सम्बन्धः बहुव्रीहौ वर्तते तथापि तस्य पठनं तत्पुरुषे कृतमासीत् इति अहं स्मरामि। भवन्तः अपि पुनः एकवारं पश्यन्तु। अस्तु, तेन कप् क्रियते बहुव्रीहेः। अतः कारीषगन्धी मातृका, कारीषगन्धी मातृका इति लभ्यते। ततः सुप्रत्यये सति कारीषगन्धिमातृकः इति प्रयोगः सिद्ध्यति इति। इदानीं मातचि परतः उदाहरणं दृष्टम्। इदानीं तत्र मातृकशब्दे परतः उदाहरणं दृष्टम्। इदानीं तत्र मातृशब्दे परतः उदाहरणं द्रष्टव्यं। वस्तुतः अस्माभिः गत उदाहरणद्वये आदौ मातृशब्दस्य स्थाने मातच् इति आदेशः कर्तव्यः प्रथमे उदाहरणे। अपि च द्वितीय उदाहरणे तत्र समासान्तः कप् प्रत्ययः नद्युतश्च इत्यनेन आनेयः। यतः कुतः? यतः मातचि परतः एव सम्प्रसारणं विकल्पेन खलु, अतः तस्य आदौ उपस्थितिः तत्र दर्शनीया निश्चयेन। एवं मातृकशब्दे परतः विकल्पेन सम्प्रसारणं खलु, अतः मातृकशब्दस्य तत्र उपस्थितिः आदौ प्रापणीया। अस्तु, तत्र अवधानं कुर्वन्तु। तृतीयं तु उदाहरणं भवति तत्र कारीषगन्धी माता, कारीषगन्ध्या माता इति। तत्र कथयति व्याख्याता शैषिककवभावे रूपम् इति। शैषिककप् तत्र न भवति। नद्युतश्च इत्यनेन यस्मिन् पक्षे कप् न भवति, अथवा वस्तुतः नद्युतश्च इत्यनेन नित्यतया कप् क्रियते, परन्तु कथमत्र विकल्पेन कपः विकल्पः कथं लभ्यते तद् व्याख्यात्रा अग्रे वक्ष्यते। सोऽपि विषयः स्पष्टः भविष्यति। एवं तर्हि कप् यत्र न वर्तते तत्र कारीषगन्ध्या माता यस्य सः कारीषगन्धी माता इति सम्प्रसारणपक्षे रूपं लभ्यते। कारीषगन्ध्या माता इति तत्र सम्प्रसारणाभावपक्षे रूपं लभ्यते। एषः
कारीषगन्ध्या माता अस्ति इत्यपि प्रयोगः, एषः कारीषगन्धी माता अस्ति इत्यपि प्रयोगः तत्र युज्यते। एवं तर्हि तत्र तदेव माता इति पिता भ्राता इत्यादिवत् तत्र तदेव सुप्रत्ययः याति, तत्र ऋवर्णस्य गुणः भवति, उपधः दीर्घः भवति, तां प्रक्रियां वयं जानीमः। शब्दाधिकारे सा प्रक्रिया पठिता वर्तते। अतः माता इति शब्दस्य यथा स्वादिकार्याणि भवन्ति तद्वद् अत्रापि स्वादिनि कार्याणि भवन्ति इत्यर्थः। कारीषगन्धी माता कारीषगन्ध्या माता इति रूपद्वयं सिद्ध्यति इत्यर्थः। समीचीनम्। एवं तर्हि भवत्सु श्रोतृषु अथवा अहम् आत्मानमपि पृच्छामि, यदि वयम् अस्मासु कति कारीषगन्ध्या माताः वर्तन्ते अथवा कति जनाः कारीषगन्ध्या मातृकाः वर्तन्ते अथवा कति च जनाः कारीषगन्ध्या मातरः वर्तन्ते इति चेत् तदेव करीषं गोमहिषादिपुरीषम् इत्युक्तं खलु। अतः महिषं त्यजामः। येषां गृहे महिष्यः भवन्ति ते तत्रापि अर्थं स्वीकर्तुं शक्नुवन्ति। गोपुरीषं तु उत्तमः विषयः। अतः येषां गृहे गावः सन्ति तासां गवां सेवायां संरताः सन्ति येषाम् अस्मत्सु मातरः, नाम अस्मत्सु येषां मातरः, ते यदा गोष्ठात् बहिः ताः अस्मन्मातरः यदा गोष्ठात् बहिः निर्गच्छन्ति तदा गोमयस्य स्पर्शद्वारा अर्थात् करीषद्वारा अर्थात् पवित्रस्य गोपुरीषस्य अथवा गोमूत्रादिस्पर्शद्वारा अस्माकं मातॄणाम् अपि वपुंषि अथवा शरीरम् अथवा शरीराणि गोमयगन्धयुक्तानि जायन्ते। अतः तत्समये वयमपि तत्र कारीषगन्धी मातरः भवामः अथवा कारीषगन्धी माताः भवामः अथवा कारीषगन्ध्या माताः भवामः। बहुवचने अपि च सम्प्रसारणविकल्पेन उच्यमानं वर्तते मया। अथवा कारीषगन्धी मातृकाः भवामः अथवा वयं तस्मिन् समये कारीषगन्ध्या मातृकाः भवामः अथवा तस्मिन् समये कारीषगन्धी मातरः भवामः अथवा कारीषगन्ध्या मातरः भवामः इति भवतां बुद्धौ किञ्चित् अस्य प्रयोगः स्थिरः भवतु। एतेन व्याजेन अयं शब्दः तत्र तिष्ठतु भवतां बुद्धौ, चिरन्तिष्ठतु इति कृत्वा, अपि च अपेक्षिते काले अस्य व्यवहारः अपि भवतु इति कृत्वा अयं विषयः मया उक्तः। यद्यपि सर्वे न भवेयुः, यतः सर्वेषां गृहे अपि गावः भवेयुः इति वक्तुं न शक्यते। गावः सन्ति चेदपि तेषां मातरः गोसम्बन्धिकार्याणि कुर्वन्ति इति अपि वक्तुं न शक्यते। परन्तु येषां तादृशी स्थितिः वस्तुतः एषा दिव्या स्थितिः इत्येव मया तु अनुभूयते। यदा गवां सान्निध्यं तत्र सौभाग्यवतामेव लभ्यते। अतः तादृशस्थितौ वयम् आत्मानं कथयितुं शक्नुमः कारीषगन्ध्या मातरः वयम् इति। अस्तु, एवञ्च अत्र अग्रे सन्ति केचन विचाराः, पश्यन्तु किं कथयति व्याख्याता। ननु मातृशब्दस्य मातजादेशे किं प्रमाणम्? एवं किल, अत्र बहुरीहौ मातृशब्दस्य मातच् इति आदेशो भवति। मातचिति चिदादेशः सः चकारस्य इति संज्ञां विधाय मात इति अकारान्तता तस्य लभ्यते। दृष्टं खलु अस्माभिः रूपद्वयमुपरि, कारीषगन्धी मातः कारीषगन्ध्या मातः इति रूपद्वये तत्र मातृशब्दस्य मातजादेशः यः क्रियते तत्र प्रमाणं किमपि सूत्रमस्ति वा? कश्चन तादृशः नियमः उक्तः वर्तते वा?
इति जिज्ञासा जायते। अपि च एका जिज्ञासा एषा द्वितीयं रूपं यद् विकल्पेन अस्माभिः दृष्टम् उपरि पश्यन्तु, कारीषगन्धिमातृकः कारीषगन्ध्यामातृकः, तत्रापि एका जिज्ञासा अस्ति। अग्रे पश्यन्तु व्याख्यानं। नद्युतश्च इति नित्यविधानात्, नाम नद्युतश्च इत्यनेन यः कपु विधीयते सः तु कपु नित्यतया खलु विधीयते, अतः नित्यविधानात् पाक्षिककप् च दुर्लभः। विकल्पेन कथं कपत्र उच्यते? कवभावपक्षे तत्र कारीषगन्धिमाता इति यः प्रयोगः उक्तः सः प्रयोगः कथमुच्यते? अतः एतद्विषयद्वयं कथं सिद्ध्यति इति, नाम नद्युतश्च इत्यनेन नित्यतया कप् विहितः, परन्तु पाक्षिकः नाम कब्रहितम् अपि रूपम् उपरि भवन्तः दर्शितवन्तः तद्। अपि च मातृ इति ऋकारान्तस्य शब्दस्य स्थाने तत्र नाम मातच् इति आदेशः कुतः इति तत्र जिज्ञासाद्वयम् अस्ति। तस्य परिहाराय कथयति व्याख्याता। इत्यत आह अत एवेति। मूले पश्यन्तु किमुक्तम्। अत एव निपातनात् मातृशब्दस्य मातजादेशः नद्युतश्च इति कब्विकल्पश्च इति। नाम अत्र वार्तिके निपातनवशादेव मातृशब्दस्य मातजादेशः अवगन्तव्यः इत्यर्थः। तादृशमातचि परतः सम्प्रसारणविकल्पः भवति इत्यपि वार्तिकेन एव उच्यमानं वर्तते। अतः वार्तिके तत्र वार्तिककृता निपातनानि अपि गृह्यन्ते, सूत्रकारेणैव कृतानि निपातनानि गृह्यन्ते इति नास्ति। कुतः? यथा अस्माकं कृते तु मुनित्रयस्यापि प्रामाण्यम् अस्ति। अतः तत्र कात्यायनः अपि ऋषिः इति कृत्वा तस्य ऋषेः वचनानुसारम् अत्र निपातनम् अवगन्तव्यम् इत्यर्थः। एवं खलु। अग्रे किमुक्तवान् मूले? नद्युतश्च इति कब्विकल्पश्च। नाम वार्तिके कप् सहितः प्रयोगः पठितः मातृक इति, कब् रहितः अपि शब्दः पठितः मातृ, नाम मातृशब्दे परतः अपि सम्प्रसारणस्य विकल्पः उक्तः। अतः तादृश कब्रहिते मातृति ऋकारान्ते शब्दे परतः विकल्पेन सम्प्रसारणं भवति इति यदुक्तं तेन ज्ञायते यत् अत्र नद्युतश्च इत्यनेन कप् विकल्पेन भवति, परन्तु अत्रैव, अन्यत्र न। अन्यत्र वयं नद्युतश्च इत्यनेन विकल्पेन कपं कर्तुं न शक्नुमः। विकल्पेन कपम् अत्रैव वयं कर्तुं शक्नुमः। अत्रैव तस्य विकल्पः निपातनवशात् ज्ञायते। समीचीनम्। एतावान् विशेषः अस्याः पङ्क्तेः। अग्रे किं कथयति व्याख्यातारं पश्यन्तु। बहुव्रीहावेव इदमिति। उपरि पश्यन्तु मूले किमुक्तं। बहुव्रीहावेव इदं, बहुव्रीहौ एव इदं, नाम बहुव्रीहौ एव अस्य प्रवृत्तिः भवति इत्यर्थः। कस्य प्रवृत्तिः भवति? वार्तिकस्य, नाम विकल्पेन सम्प्रसारणस्य। कथयति नेह अत्र न भवति, क्व न भवति। कारीषगन्ध्यायाः माता कारीषगन्ध्या माता इति। अत्र षष्ठीतत्पुरुषः वर्तते। अतः अत्र सम्प्रसारणं न भवति, न सम्प्रसारणं भवति, न च तद्विकल्पः। अतः अत्र कारीषगन्ध्या माता इत्येव उदाहरणम् अस्माभिः ज्ञातव्यं। समीचीनम्। दृष्टानि च भवद्भिः उदाहरणानि उपरि वार्तिकस्य त्रीण्यपि उदाहरणानि। तेषु त्रिषु अपि उदाहरणेषु अस्माभिः बहुव्रीहिः अत एव आश्रितः। अस्तु। अग्रे किं कथयति? व्याख्यातारं पश्यन्तु। मातजिति चित्करणं स्वरार्थम् इत्यतः। नाम मातच् इत्यस्य चित्करणं कुतः? मात इत्येव पठतु साक्षात्।
मातृकमातृषु इत्येव खलु पठितुं शक्यते। चित्करणं कुतः? चकारः अनुबन्धः कुतः योजितः इति चेत् स्वरार्थं तच्चित्करणं स्वदा च इति यस्य सः चित् चितः करणं चित्करणम्। अतः तत् स्वरार्थम् इत्यतः चित्स्वरार्थम् इत्यादितिः। उपरि मूले पश्यन्तु। चित्तसामर्थ्यात् क्षन्तव्यः व्याख्यात्रापि स्वरार्थम् इति नोक्तं, चित्सामर्थ्यादिति नाम स्थूलपदे पूर्वं तु पङ्क्तौ तु अवतरणिकायां तु स्वरार्थम् इत्येव उक्तं। मातजिति चित्करणं स्वरार्थं, ततः अग्रे किमुक्तं, चित्तसामर्थ्यादिति तन्मूले उक्तं। किमुक्तं? चित्तसामर्थ्यात् चित्स्वरो बहुव्रीहिस्वरं बाधते इति। बहुव्रीहिस्वरस्य बाधकस्वरः भवति चित्स्वरः। बहुव्रीहिस्वरः कथं भवति, कः भवति, तत्सर्वं स्वरप्रकरणे वयं पठिष्यामः। चित्स्वरः तत्र कः भवति इत्यपि तत्रैव पठिष्यामः। सद्यः बहुव्रीहेः अपवादस्वरस्य प्रवृत्तिः अपेक्षिता वर्तते चित्स्वरस्य इति कृत्वा अत्र मातच्चः चित्करणं कृतं वर्तते। अन्यथा बहुव्रीहिस्वरस्य एव प्रवृत्तिः भवति स्म, सा तु नापेक्षिता। अतः अस्य चित्त्वं विहितम्। समीचीनम्। एतावान् विषयः एतत् सूत्रगतः वर्तते बन्धुनि बहुव्रीहौ इति। समीचीनम्। एवञ्च षष्ठाध्यायस्य प्रथमपादस्य सूत्रद्वयं सम्प्रसारणविधायकं सूत्रम् अपि समासाश्रयपरं भवति इति कृत्वा अत्र तयोः अत्र उपन्यासः कृतः। शनः सम्प्रसारणं पुत्रपत्योस्तत्पुरुषे इत्यस्य अपि च बन्धुनि बहुव्रीहौ इत्यस्य। ततः पूर्वं सम्प्रसारणस्य इति तु तृतीयपादस्य एव एकं सूत्रम् अत्र प्रयोजनवशात् स्वीकृतं। तेन दीर्घः कर्तव्यः आसीत्, अतः तस्य अत्र व्याख्यानं कृतं। समीचीनम्। अस्तु, इदानीं तत्र अग्रे अग्रिमं सूत्रम् अस्माभिः पठ्यते। पुनः इदानीं तृतीयः पादः प्रविश्यते। तृतीयपादे इदानीं पुनः प्रविशामः। तत्र सूत्रं भवति अग्रिमं, नाम उत्तरपदे इति अधिकारे अस्माभिः इतोपि इतः अग्रे प्रवेष्टव्यं वर्तते। सूत्रं भवति एवं। कथम्? इष्टकेशिकामालानां, पुनः पठामि, इष्टकेशीकामालानां चिततूलभारिषु इति। अस्य सूत्रस्य पदच्छेदः द्रष्टव्यः। इष्टकेशीकामालानाम् इति तृतीयाविभक्तेः षष्ठीविभक्तेः बहुवचनं भवति। चिततूलभारिषु इति सप्तमीविभक्तेः बहुवचनं भवति। समस्तपदद्वयम् इदं वर्तते, समासः वर्तते उभयत्रापि। एवं किल? इष्टका च इषीका च, किम्? इष्टका च इषीका च माला च, इष्टकेशिकामालाः तासाम् इष्टकेशिकामालानाम् इति। चिततूलभारिषु चितञ्च पूलञ्च भारी च, चिततूलभारीणि, अथवा पुल्लिङ्गे यदि कर्तव्यं तर्हि चितश्च तूलश्च भारी च, चिततूलभारिणः तेषु चिततूलभारिषु। आम्, पुल्लिङ्गे स्वीकर्तव्याः एते शब्दाः वा नपुंसकलिङ्गे स्वीकर्तव्याः अथवा केषु लिङ्गेषु इमे सन्ति तत्तु उदाहरणे भवतु। एवञ्च पदद्वयेपि अस्माभिः इतरेतरयोगद्वन्द्वसमासः दृष्टः उभयत्रापि। समीचीनम्। अत्र इको ह्रस्वो ञोगालवस्य इत्यनेन सूत्रेण ह्रस्वः इति अनुवर्तते।
पठितानि खलु सूत्राणि अस्माभिः पूर्वं पश्यन्तु। अत्रैव प्रकरणे इको ञो इको इको ञो ह्रस्वो इको ह्रस्वो ञो गालवस्य। ततः परं किं पठितम्? एकतद्धिते च। ततः परं किं पठितम्? तत्र संज्ञाच्छन्दसोर्बहुलम् इत्यपि खलु पठितम्। ततः परं त्वे च इति पठितं। तन्मध्ये प्रथमाध्यायस्य सूत्रद्वयम् उक्तं दीर्घविधायकं नैव सम्प्रसारणविधायकं सम्प्रसारणव्याजेन तत्र दीर्घोऽपि उक्तः सम्प्रसारणस्य इति सूत्रेण। इदानीं पुनः तस्मिन् एव ह्रस्वक्रमे आगतः अस्ति ग्रन्थकारः। क्रमः अतः अष्टाध्याय्यां सूत्रक्रमः तु भवतां पुरतः अस्ति एव। अतः भवतां नाम अष्टाध्याय्यां वयं कुत्र प्रचलन्तः स्मः, सः विषयः बुद्धेः नापसरेत् कदापि इति मया पुनः पुनः उच्यते। तदा पूर्णतया काचित् स्पष्टता भवति वयं किं पठन्तः स्मः। अन्यथा कौमुद्यां जनः भ्रान्तः भवितुम् अर्हति। यथा व्याख्याता अपि भ्रान्तः जातः। तत्र शनसम्प्रसारणपुत्रपत्योः सत्पुरुषे इत्यत्र उत्तरपदाधिकारस्थं तत्सूत्रं कथयन् अस्ति। तथा कथं? तत्तु उत्तरपदाधिकारे नास्ति एव। अतः अष्टाध्यायीम् अवश्यं पुरतः स्थापयन्तु इति पुनः पुनः उच्यते। तथा तेन भ्रान्तयो न भवन्ति। अस्तु, तर्हि ह्रस्वविधायकं सूत्रं वयम् इतोपि अग्रे पठन्तः स्मः। एतत् सूत्रं भवतु। अनुवृत्त्यादिकम् अत्र उत्तरपदे इति च अनुवर्तते इति सर्वम् अस्माभिः दृष्टम्। इदानीं सूत्रार्थः उदाहरणानि च द्रष्टव्यानि सन्ति। किं कथिति व्याख्याता? इष्टकेशिका उत्तरपदे इत्यधिकृतं सत्यं तदधिकृतम् अत्र युज्यते। यतः उत्तरपदाधिकारे अस्ति इदं सूत्रम्। अग्रे कथयति तल्लब्धं पूर्वपदम् इष्टकादिभिर्विशेष्यते। नाम उत्तरपदे इति यः अधिकारः आयातः, उत्तरपदे इति अधिकारसामर्थ्यादेव पूर्वपदस्यापि लाभः भवति खलु। लाभो नाम प्राप्तिः। पूर्वपदमपि अत्र लब्धं भवति खलु। एवं खलु। अतः किं कथयति? तल्लब्धं पूर्वपदं यल्लब्धं तद् इष्टिकादिभिः विशेष्यते। इष्टकादिभिः क्षन्तव्यः, इष्टिकादि नास्ति, इष्टकादिभिः विशेष्यते। इष्टकेशिकामालानाम् इत्यत्र ये शब्दाः तत्र षष्ठ्यन्ततया निर्दिष्टाः वर्तन्ते, नाम षष्ठ्यन्तेन पदेन निर्दिष्टाः ये शब्दाः वर्तन्ते, तैः सह विशेष्यते। अतः तदन्तविधिः जायते। तदन्तविधिद्वारा इष्टकादीनां तदन्तानां च इति अर्थः तत्र लप्स्यते। भवतु। अग्रे कथयति व्यपदेशिवद्भावात् तेषामपि ग्रहणं। नाम अत्र इष्टकादयः ये पठिताः त्रयः, इष्टका, इशीका, माला, एते अन्ते सन्ति येषां तादृशाः शब्दाः अपि अत्र पूर्वपदत्वेन गृहीष्यन्ते। समीचीनम्। अपि च व्यपदेशिवद्भावेन एते अपि गृहीष्यन्ते। व्यपदेशिवद्भावः नाम स एव आद्यः, स एव मध्यमः, स एव अन्त्यः, नाम एते स्वस्य एव अन्त्याः भवन्ति। तदन्तविधिः उभयत्रापि भवति, परन्तु स्वस्य एव अन्त्याः, स्वस्य एव अन्ते एते भवन्ति। मालाशब्दः स्वयमेव स्वस्य अन्ते भवति व्यपदेशिवद्भावेन इति अस्माभिः बहुत्र व्यपदेशिवद्भावचर्चा प्राक्तनप्रकरणेषु कृता वर्तते। अतः नायं विषयः भवतां कृते जटिलः इति अहं भावयामि। अतः अत्र अवधानं कुर्वन्तु। नाम इष्टकादयः ये पठिताः सन्ति सूत्रे, ते येषाम् अन्ते वर्तन्ते तादृशानां तदन्तानाम् अत्र पूर्वपदत्वेन ग्रहणं भविष्यति इत्येकम्। मालादीनां नाम इष्टकादीनाम् अपि अत्र ग्रहणं भविष्यति व्यपदेशिवद्भावेन। ते स्वस्य एव अन्ते भवन्ति इति व्यपदेशिवद्भावाख्यं सिद्धान्तं पुरस्कृत्य। समीचीनम्। अग्रे किं कथयति? उत्तरपदाधिकारस्यापि
पदाधिकाराभ्युपगमात् पदाङ्गाधिकारे तस्य च तदन्तस्य च इति वचनेन वा तेषां ग्रहणम् इति। तत्र उत्तरपदाधिकार नाम अन्या काचित् युक्तिः उच्यमाना वर्तते। अन्या का युक्तिः उच्यमाना वर्तते इति चेत् उत्तरपदाधिकारः यः वर्तते सोऽपि एकः पदाधिकारः एव वर्तते। यद्यपि पदस्य इति अधिकारस्तु अग्रे आरब्धः भवति, षष्ठाध्यायेन भवति, एवं किल। तर्हि परन्तु पदं भवतु कीदृशं वा पदं भवतु, उत्तरपदम् इत्यत्रापि पदचर्चा अस्ति एव खलु। अतः उत्तरपदमपि पदाधिकारः एव वर्तते इति कृत्वा अत्र तदेव तस्य नाम उत्तरपदाधिकारस्य अपि पदाधिकाराभ्युपगमात् नाम अयमपि एकः कश्चन पदाधिकारः एव वर्तते इति कृत्वा पदाङ्गाधिकारे तस्य च तदन्तस्य च इति वचनेन वा तेषां ग्रहणम्। परिभाषा काचित् पदाङ्गाधिकारे तस्य च तदन्तस्य च ग्रहणं नाम पदाधिकारे अङ्गाधिकारे च यत् पठितं तर्हि तत्र तस्य तदन्तस्य च ग्रहणं भवति इति। अतः इष्टकादीनामपि ग्रहणं भविष्यति, इष्टकान्तादीनामपि ग्रहणं भविष्यति इत्यर्थः। इति सामान्येन उत्तरपदाधिकारे तस्य पदाधिकारत्वं यदि कथयामः तर्हि, परन्तु यत्र तु शुद्धः उत्तरपदाधिकारः स्वीक्रियते अस्माभिः तत्र तु तदन्तविधिः न इति। नाम तदन्तविधिः कस्मिन् विषयेन? प्रत्ययग्रहणे यस्मात् स विहितः तदादेस्तदन्तस्य ग्रहणम्। अत्र च प्रत्ययस्य चर्चा नास्ति। अत्र तु पूर्वं ये शब्दाः अपेक्षिताः तेऽपि गृहीताः, उत्तरतः ये शब्दाः वर्तन्ते तेऽपि अत्र गृह्यमाणाः सन्ति एव। अतः एवं सर्वत्र समन्वयनं कर्तव्यम्। अत्र उत्तरतः प्रत्ययचर्चा नास्ति। उत्तरतः तु साक्षात् चिततूलभारिणः एते शब्दाः उक्ताः एव। अतः प्रत्ययग्रहणे तद् यस्मात् सः विहितः इत्यादि परिभाषामादाय तु अत्र शङ्का एव न कर्तव्या। समीचीनम्। अस्तु, ततः अग्रे किं कथयति? नाम यद्यपि एकक्षणं ततः अपि पूर्वं यद्यपि हृदयस्य हृल्लेखदण्डासेषु इत्यत्र किं पठितम् अस्माभिः? नाम उत्तरपदाङ्गाधिकारे तदन्तविधिर्नास्ति। तर्हि तत्र उत्तरपदाधिकारे तत्र उत्तरपदत्वेन यत् तिष्ठति तस्मिन् विषये तदन्तविधिर्नास्ति। अतः अत्र परतः चितादयः एव स्वीकर्तव्याः, न तु चितान्ताः अपि स्वीकर्तव्याः। परन्तु पूर्वपदे तु तत्र पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषायाः उपस्थित्या तस्याः उपस्थितिः कथम्? उत्तरपदमपि किमपि पदमेव भवति। अतः पदाधिकारत्वं यदि अस्य अधिकारस्य स्वीक्रियते तदा वयं तया परिभाषया अत्र प्राक्तनानां तत्र इष्टकादीनाम् अपि ग्रहणं करिष्यामः, इष्टकान्तानामपि ग्रहणं करिष्यामः। उभयतः अपि अग्रे रूपम् अस्माभिः द्रक्ष्यते इत्यर्थः। यदि द्वितीये अत्र प्रकारे सन्तुष्टिर्नास्ति तर्हि प्रथमः प्रकारः यः उक्तः व्यपदेशीवद्भावः सः अस्माभिः गृहीतुं शक्यते। प्रथमे प्रकारे काचित् आपत्तिः विप्रतिपत्तिः काचित् यदि दृश्यते तर्हि द्वितीयः प्रकारः अपि अस्माभिः गृहीतुं शक्यः इति तत्र व्याख्यात्रा उच्यते। एवं रीत्या द्वितीयः प्रकारः यः उक्तः तत्र उदग्रन्थस्थं प्रमाणं तु अन्वेष्टव्यं। शेखरे एवं चर्चा कृता वा, भाष्ये एवं चर्चा कृता वा, काशिकायाम् एवं चर्चा कृता वा, तत्तु एकम् अनुसन्धानं कर्तव्यं। परन्तु प्रकृतव्याख्यातुः अनुसारम् अस्माभिः इदं दृश्यमानं वर्तते तावदेव। आम्, यदि एकः एव पक्षः तेन उपस्थाप्येत, कः?
पदाङ्गाधिकारे तस्य च तदन्तस्य च इति परिभाषामादाय इत्येकः एव पक्षः यदि व्याख्यात्रा उपस्थाप्यते स्म तर्हि तु वयं निश्चयेन तत्र उद्ग्रन्थानां दर्शनं कुर्मः स्म। परन्तु प्रकारान्तरम् अपि एतेन उक्तं, नाम व्यपदेशीवद्भावेन कथं तत्र एतदन्तानामपि ग्रहणं भवति, अपि च एतेषामपि ग्रहणं भविष्यति उदाहरणस्वीकारे, नाम ह्रस्वे कर्तव्ये। अतः पक्षद्वयेन वयं सद्यः सन्तुष्टाः स्मः। विशेषेण तु जिज्ञासायै वयम् उद्ग्रन्थान् द्रष्टुं शक्नुमः, तत्र नास्ति क्लेशः। भवतु, सद्यः तु वयम् अत्र एतावन्तं व्याख्यातुः विचारम् अवगत्य तत्र सूत्रार्थप्रपञ्चं प्रवेक्ष्यामः, परन्तु ततः पूर्वं किमपि अन्यदपि कथयन्नस्ति। किं कथयति? इको ह्रस्वः इत्यतः ह्रस्वः इत्यनुवर्तते, तत्तु पूर्वम् अस्माभिः उक्तमेव। तदाह किमाह? सूत्रार्थमाह इष्टकादीनां तदन्तानां चेति, अतः सूत्रार्थः द्रष्टव्यः। किं कथयति सूत्रार्थे? इष्टकादीनां तदन्तानां च पूर्वपदानां, पश्यन्तु, इष्टकादीनाम् इति एकः विषयः, तदन्तानां च नाम इष्टकादयः एते त्रयः शब्दाः येषाम् अन्ते भवन्ति, तेषां च पूर्वपदानां, नाम पूर्वपदत्वेन अत्र इष्टकादयः भवन्ति अथवा इष्टकान्ताः भवन्ति इत्यर्थः। पूर्वपदानां चितादिषु, चितादयः ये त्रयः पठिताः तेषां यथासङ्ख्यं प्रवृत्तिः भविष्यति। पूर्वपदम् इष्टका इति वा इष्टकान्तम् इति वा अस्ति, ततः चितशब्दे परतः एव ह्रस्वः। पूर्वपदं द्वितीयम् इषीका इति वर्तते अथवा इषीकान्तं वर्तते, तर्हि ततः द्वितीये तूलशब्दे परतः एव ह्रस्वः। एवमेव पूर्वपदं माला इति शब्दः मालान्तः इति वा शब्दः, तर्हि तस्मिन् पूर्वतः ततः परे भारी इति शब्दे परतः, भारिन् इति नकारान्ते शब्दे परतः एव ह्रस्वः वक्तव्यः। अतः यथासङ्ख्यमनुदेशः समानाम् इत्यपि नियमः अत्र उपस्थितः भवति, तदपि भवद्भिः स्मर्तव्यम्। समीचीनम्। आम्, तर्हि किं कथयति? इष्टकचितं, मूले उदाहरणद्वयं दत्तं खलु। इष्टकचितं पक्वेष्टकचितम् इति उदाहरणद्वयं साधनीयं वर्तते। इष्टकचितम् आदौ अत्र ह्रस्वयुक्तम् उदाहरणं साधयामः। इष्टकचितं किं कथयति? विग्रहः कथम् इति चेत्, इष्टकाभिः चितं, चयने इति भवति कदाचित् निर्माणार्थे, चयने नाम इष्टकाभिः चितं, तत्र इष्टकाः भवननिर्माणे तदेव इष्टका नाम भवननिर्माणे प्रयुज्यमानः कश्चन पाषाणखण्डविशेषः अथवा मृद्खण्डविशेषः, मृत्तिकाखण्डविशेषो वा। अतः तैः चितं, ताभिः चितम्, इष्टकाशब्दः स्त्रीलिङ्गे। इष्टका इत्यत्र प्रत्यस्थात्कात् इत्यनेन इत्वं तु न शङ्क्यम्, अतः सः विचारः अग्रे यद्यपि आगमिष्यति, परन्तु सद्यः भवतां यदि तादृशी शङ्का जाता स्यात् तर्हि तस्याः परिहाराय उच्यते। कुतः न शङ्क्यम्? अत एव निपातनात् इत्वाभावः। निपातनं क्व? इष्टका ईशीकामालानाम् इत्यादिसूत्रे निपातनवशात् इति अर्थः इति सद्यः बुद्धौ स्थापयन्तु। अस्मिन् विषये विस्तरेण अग्रे चर्चाः भविष्यन्ति। भवतु। अस्तु। अतः तर्हि किम्? इष्टकाभिः चितम् इति तत्र लौकिकविग्रहः, इष्टकाभिसचितसु इति अलौकिकविग्रहः। अत्र चितम् इत्यनेन प्रायः निर्माणार्थः ग्राह्यः। एवं रीत्या इष्टकाभिः तस्य भित्त्याः निर्माणम् इति वा तत्र अर्थः ग्राह्यः इति मे भाति। भवतु, प्रयोगास्तु अन्वेष्टव्याः। आम्, तर्हि तत्र कर्तृकरणे कृता बहुलम् इत्यनेन भवति समासः। व्याख्याता पश्यन्तु, व्याख्यातारं सः कथयन् अस्ति। इष्टिकाभिश्चितमिति विग्रहः कर्तृकरणे कृता बहुलम् इति समासः। समासः प्रातिपदिकसंज्ञा सुबुलुकु
इष्टका चिता इति अवशिष्यते। चित इति क्तान्तः प्रयोगः, क्तश्च कृत्, अतः कर्तृकरणे कृता बहुलम् इत्यनेन समासः अत्र जातः। आं तर्हि तदेव इष्टका चिता इत्यवस्थायाम् इष्टका इत्यस्य ह्रस्वः भवति। इष्टका इत्यत्र ककारोत्तरवर्तीयः आकारः तस्य ह्रस्वः भवति, ह्रस्वत्वेन अ इति लभ्यते। अतः इष्टकचितम् इति प्रयोगः सिद्ध्यति। कथयति तदन्तविधेः प्रयोजनमाह। अस्माभिः तदन्तविधिः प्रतिपादितः उपरि खलु विशेष्यविशेषणभावमादाय। नाम इष्टकान्तस्यापि ह्रस्वो भविष्यति। तत्र उदाहरणं किं? पक्वेष्टकचितं। पक्वाश्च एषा, अथवा बहुवचने पक्वाश्च इमाः इष्टकाः पक्वेष्टकाः। नाम तत्र आयताकारकं मृद्खण्डविशेषं निर्माय तद् वह्नौ प्रतापयामः, अथवा वह्नेः तेजसि तापयामः कस्मिंश्चित् तत्र भूभागविशेषे अथवा यन्त्रविशेषे संस्थाप्य तस्मिन् यन्त्रविशेषे अधस्तात् अग्निं प्रज्वाल्य सम्यक्तया अत्यूष्णतां तत्र उत्पाद्य तदा तस्याः इष्टकायाः परिपाकः जायते। नाम अग्नौ तापं तस्याम् इष्टकायां दार्ढ्यं जायते। अतः तादृश्यै इष्टकायै व्यवहारो भवति पक्वेष्टका इति। नाम एषा इष्टका पक्वा जाता वर्तते। नाम अस्याः अग्नौ परितापेन सम्यक्तया परिपाकः नाम दार्ढ्यं जातं वर्तते इत्यर्थः अत्र पक्वशब्देन ग्राह्यः। अतः पक्वाश्च इमाः इष्टकाश्च पक्वेष्टकाः, ताभिः पक्वेष्टकाभिः चितं पक्वेष्टकचितं। पूर्वसमासः प्रातिपदिकसंज्ञा सुब्लुकी सति पक्वेष्टका चित इत्यवस्थायां चितशब्दे परतः इष्टकान्तस्यापि पक्वेष्टका इत्यस्य ह्रस्वः, आकारस्य ह्रस्वः पक्वेष्टका चिता इति लभ्यते। अतः पक्वेष्टकचित सु अं पक्वेष्टकचितम् इत्यादि तत्र प्रयोगः सिद्ध्यति। अस्तु, पक्वेष्टकचितं गृहम् इति वा भवितुम् अर्हति, अथवा यत्किमपि। अग्रिमः शब्दः कः वर्तते? इष्टकादिषु इति चेत् इषीका इति वर्तते। अपि च चितादिषु अग्रिमः शब्दः तूल इति शब्दः। अतः अनयोः इदानीं समासं विधाय ह्रस्वविधिः कर्तव्यः वर्तते। किं कथयति व्याख्याता? इषीकायाः तूलम् इति विग्रहः इत्युच्यते। इषीका तत्र काष्ठस्य लघुः दण्डाकारकः कश्चन खण्डविशेषः, कश्चन वस्तुविशेषः। अहम् एकक्षणं कोशं पश्यन्नस्मि। ईशिका आम् अस्ति। शब्दकल्पद्रुमे किं कथ्यते? ईष्यते इति ईषेः कित् ह्रस्वश्च तीकन् प्रत्ययः ह्रस्वश्च। गजाक्षिकूटकः, ओहो तथा वा? हस्तिचक्षुर्गोलकः तूलिका, हस्तिचक्षुर्गोलकः इति अमरः, तूलिका इति रायमुकुटः, काशतृणं नाम तृणविशेषः भवति। नाम गजाक्षिकूटकः नाम गजस्य अक्षि यद्भवति तस्य कूटकः सः भवति सा भवति का इषीका इति। तदेव आहत्य तस्य स्वरूपं भवन्तः एवम् अवगच्छन्तु। नाम तत्र शलाकाविशेषः
परन्तु काष्ठस्य शलाकाविशेषः सः भवति। अतः तत्र तादृशः अत्र इषिका इति शब्देन गृह्यते। तस्य च उदाहरणम् अस्माभिः एतद् उदाहरणद्वयम् अस्माभिः साधनीयं वर्तते। तच्च उदाहरणद्वयं वयं श्वः साधयिष्यामः। अवशिष्टम् उदाहरणद्वयम् अद्य तावत् अस्य पाठस्य अत्रैव मङ्गलं भवति। मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासाश्रयविधिप्रकरणस्य 10मः पाठः एषः समाप्तिं गतः। सर्वेभ्यः श्रोतृभ्यः नमः।